अथ 12 सर्गः कैकेयी निवर्तनप्रयासः। ततः श्रुत्वा महाराजः कैकेय्या दारुणं वचः चिन्तामभिसमापेदे मुहूर्तं प्रदताप च। किं नु मे यदि वा स्वप्नाश्चित्तमोहोऽपि वा मम अनुभूतोऽपि सर्गो वा मनसो वाप्युपद्रवः इति सञ्चिन्त्य तद्राजानाध्यगच्छत्तदा सुखं प्रतिलभ्या ततः संज्ञां कैकेयी वाक्यताडितः व्यथितो विक्लवश्चैव व्याघ्रीं दृष्ट्वा यथा मृगः असंवृतायमासीनो जगत्यां दीर्घमुच्छ्वसन् मण्डले पन्नगोरुद्धो मन्त्रैरिव महाविशः अहोधिगति सामर्शो वाचमुक्त्वा नराधिपः मोहमापेदिवान् भूयः शोकोपाहतचेतनः चिरेण तु नृपः संज्ञां प्रतिलभ्या सुदुःखितः कैकेयीमब्रवीत् क्रुद्धः प्रदहन्निव चक्षुषा दृशंसे दुष्टचारित्रे कुलस्यास्या विनाशिनि किं कृतं तव रामेण पापे पापं मयापि वा सदा ते जननी तुल्यां वृत्तिं वहति राघवः तस्यैवा त्वमनर्थाय किं निमित्तमिहोद्यत त्वं मयात्मा विनाशाय भवनं त्वं निवेशित अभिज्ञानान् नृपसुतान् व्यालेतीक्ष्णविषा यथा जीवलोको यदा सर्वो रामस्याः गुणस्तवम् अपराधं कमुद्दिश्य त्यक्ष्यामीष्टमहं सुतं कौसल्या वा सुमित्रां वा त्यजेयामपि वा श्रियं जीवितं वात्मनो रामं न त्वेवा पितृवत्सलं परा भवति मे प्रीतिर्दृष्ट्वा तनयमग्रजम् अपश्यतस्तु मे रामं नष्टा भवति चेतना तिष्ठे लोको विना सूर्यं सस्यं वा सलिलं विना न तु रामं विना देहे तिष्ठेत्तु मम जीवितं तदलं त्यज्यतामेषा निश्चयः पापनिश्चये अपि ते चरणौ मूर्धा स्पृशाम्येषा प्रसीद मे किमिदं चिन्तितं पापे त्वया परमदारुणम् अथा जिज्ञाससे मां त्वं भरतस्य प्रिया प्रिये अस्तु यत्तत्त्वया पूर्वं व्याहृतं राघवं प्रति समे ज्येष्ठः सुतः श्रीमान् धर्मज्येष्ठे इतीव मे तत्त्वया प्रियवादिन्या सेवार्थं कथितं भवेत् तच्छ्रुत्वा शोकसन्तप्ता सन्तापयसि मां भृशम् आविष्टासि गृहे शून्ये सा त्वं परवशं गता इक्ष्वाकूणां कुले देवी सम्प्राप्तः समहानयम् अनयोनयसम्पन्ने यत्र ते विकृता मतिः न हि किञ्चिदयुक्तं वा विप्रियं वा पुरा मम अकरोस्त्वं विशालाक्षी तेन न श्रद्धधाम्यहं ननु ते राघवस्तुल्यो भरतेन महात्मना बहुशो हि सुबाले त्वं कथायसे मम तस्य धर्मात्मनो देवी वने वासं यशस्विनः कथं रोचयसे भीरु नववर्षाणि 5 च अत्यन्ता सुकुमारस्य तस्य धर्मे धृतात्मनः कथं रोचयसे वासं मरण्ये भृशदारुणे रोचयस्यभिरामस्य रामस्य शुभलोचने तव शुश्रूषमाणस्य किमर्थं विप्रवासनं रामोऽपि भारताद्भूयस्तव शुश्रूषते तदा विशेषं त्वयि तस्मात्तु भरतस्य न कल्लक्षये शुश्रूषां गौरवं चैव प्रमाणं वचनक्रियां कस्ते भूयस्तरां कुर्यादन्यत्र मनुजर्षभात् बहूनां श्रीसहस्राणां बहूनां चोपजीविनां परिवादोपवादो वा राघवेनोपपद्यते सान्त्वयन् सर्वभूतानि रामः शुद्धेन चेतसा गृह्णाति मनुजव्याघ्रः प्रियैर्विषयवासिनः सत्येन लोकान् जयति दीनान्देनेन राघवः गुरून् शुश्रूषया वीरो धनुषा युधि शात्रवान् सत्यं दानं तपस्त्यागो मित्रता शौचमार्जवं विद्या च गुरुशुश्रूषा ध्रुवाण्येतानि राघवे तस्मिन्नार्जवसम्पन्ने देवी देवोपमे कथं पापमाशंससे रामे महर्षि समतेजसि
न स्मारम्या प्रियं वाक्यं लोकस्य राम्या प्रियं वाक्यं लोकस्य प्रियवादिनः स कथं तत्कृते रामं वक्ष्यामि प्रियमप्रियं क्षमा यस्मिंस्तपस्त्यागः सत्यं धर्मः कृतज्ञता अविहिंसा च भूतानां तमृते का गतिर्मम मम वृद्धस्य कैकेयी गतां तस्या तपस्विनः दीनं लालप्यमानस्या कारुण्यं कर्तुमर्हसि पृथिव्यां सागरान्तायां यत्किञ्चिदधिगम्यते तत्सर्वं तव दास्यामि मा च त्वं मन्युराविशेत् अञ्जलिं कुर्मि कैकेयी पादौ चापि स्पृशामि ते शरणं भव रामस्य मार्धर्मो मामिह स्पृशेत् इति दुःखाभिसन्तप्तं विलपन्तमचेतनं घूर्णमानं महाराजं शोकेन समिभिप्लुतं पारं शोकाणवस्याशु प्रार्थयन्तं पुनः पुनः प्रत्युवाचाथ कैकेयी रौद्रतरं वचः यदि तत्त्वापवरौ राजन् पुनः प्रत्यनुतप्यसे धार्मिकत्वं कथं वीरा पृथिव्यां कथयिष्यसि यदा समेता बहवस्त्वया राजश्चयः सह कथयिष्यन्ति धर्मज्ञा तत्र किं प्रतिवक्ष्यसि यस्याः प्रसादे जीवामि या च मामभ्युपालयत् तस्याः कृतं मया मिथ्या कैकेय्या इति वक्ष्यसि किल्बिषं त्वं नरेन्द्राणां करिष्यसि नराधिप यो दत्त्वा वरमद्यैव पुनरन्यानि भाषसे शभ्यै श्येनाकपोतीये स्वामं संपक्षिणे ददौ अलर्कश्चिक्षुषी दत्त्वा जगामागतिमुत्तमां सागरः समयं कृत्वा न वेलामतिवर्तते समयं मानृतं कार्षीः पूर्ववृत्तमनुस्मरन् सत्त्वं धर्मं परित्यज्य रामं राज्येऽभिषिच्य च सह कौसल्यया नित्यं रन्तुमिच्छसि दुर्मते धर्मो वा सत्यं वा यदि वा नृतं यत्त्वया संश्रुतं मह्यं तस्या नास्ति व्यतिक्रमः अहं हि विषमद्वैवा पीत्वा बहो तव कृतः पश्यतस्ते मरिष्यामि रामो यद्यभिषिच्यते एकाहामपि पश्येयं यद्यहं राममातरम् अञ्जलिं प्रतिगृह्णन्तीं श्रेयो ननु मृतिर्मम भरतेनात्मना चाहं शपेते मनुजाधिप यथा नान्येन तुष्येयं मृतो रामविवासनात् एतावदुक्त्वा वचनं कैकेयी रामः विलपन्तं च राजानं न प्रतिव्याजहार सा श्रुत्वा च राजा कैकेय्या वाक्यं परमदारुणं रामस्य च वने वासामैश्वर्यं भरतस्य च नाभ्यभाषत कैकेयीं मुहूर्तं व्याकुलेन्द्रियः प्रेक्षतानिमिषो देवीं प्रियमप्रियवादिनीं तां हि वज्रसमां वाचामाकर्ण्या हृदयच्छिदं दुःखशोकमयीं घोरां राजाना सुखितोऽभवत् सदेव्या व्यवसायं च घोरं च शपथं कृतं ध्यात्वा रामेति निःश्वस्या छिन्नस्तरुरिवापतत् नष्टचित्तो यथोन्मत्तो विपरीतो यथातुरः हृततेजा यथा सर्पो बभूवा जगतीपतिः दीनयातो गिरा राजा इति होवाच कैकेयीम् अनर्थामिममर्थाभं केन त्वमुपदर्शिता भूतोपाहतचित्ते वा भ्रुवन्तीं मां न लज्जसे शीलव्यसनमेतत्ते नाभिजानाम्यहं पुरा बालायास्तत्विदानीं ते लक्ष्ये विपरीतवत् कुतो वा ते भयं जातं या त्वमेवं वैधम्बरं राष्ट्रे भरतमासीनं वृणीषे राघवं वने विरामैतेन भावेन त्वमेतेन नृतेन वा यदि भर्तुः प्रियं कार्यं लोकस्य भरतस्य च नृशंसे पापसङ्कल्पे क्षुद्रे दुष्कृतकारिणि किं नु दुःखमलीकं वा मयि रामे
मयि रामे च पश्यसि न कथञ्चिदृते रामात् भरतो राज्यमावसेत् रामादपि हितं मन्ये धर्मतो बलवत्तरं कथं द्रक्ष्यामि रामस्य वनं गच्छेति भासिते मुखवर्णं विवर्णं तं यथैवेन्दुमुपप्लुतं तां हि मे सुकृतां बुद्धिं सुहृद्भिः सह निश्चिता कथं द्रक्ष्याम्यपावृत्तं वृत्तां परैरिव हतां च मुं किं मां स्ववक्ष्यन्ति राजानो नानाद्विग्भ्यः समागताः बालो बतायमैक्ष्वाकश्चिरं राज्यमकारयत् यदा तु बहवो वृद्धा गुणवन्तो बहुश्रुताः परिप्रक्ष्यन्ति काकुत्स्थं वक्ष्यामि किमहं तदा कैकेय्या क्लिश्यमानेन पुत्रः प्रव्राजितो मया यदि सत्यं ब्रवीम्येतत् तदसत्यं भविष्यति किं मां वक्ष्यति कौसल्या राघवेव नमास्ति ते किं चैनां प्रतिवक्ष्यामि कृत्वा विप्रियमीदृशं यदा यदा च कौसल्या दासीवच्छ सुखीव च भार्यावद्भगिनीवच्छा मातृवच्छोपतिष्ठति सततं प्रियकामा मे प्रियपुत्रा प्रियं वद न मया सत्कृता देवी सत्कारार्हा कृते तव इदानीं तत्तपतिं मां यन्मया सुकृतं मयि अपथ्यव्यञ्जनापेतं भुक्तमन्निमवातुरं विप्रकारं च रामस्य सम्प्रयाणं वनस्य च सुमित्रा प्रेक्ष्य वै भीता कथं मे विश्वसिष्यति कृपणं बत वैदेही श्रोष्यसि द्वयमप्रियं मां च पञ्चत्वमापन्नं रामं च वनमाश्रितं वैदेही बत मे प्राणान् शोचन्तीं क्षपयिष्यति हीना हिमवतः पार्श्वे किन्नरेणेव किन्नरी न हि राममहं दृष्ट्वा प्रवसन्तं महावने चिरं जीवितुमाशंसे रुदन्तीं चापि मैथिलीं सा नूनं विधवा राज्यं सपुत्राकारयिष्यसि सतीं त्वामहमन्त्यन्तं व्यवस्याम सतीं रूपिणीं विषसंयुक्तां पीत्वेवा मदिरां नरः अनृतैर्बत मां सान्त्वयन्ती स्म भाषसे गीतशब्देन समृद्ध्या लुब्धो मृगमिवाव्यधिः अनार्या इति मामार्याः पुत्रविक्रयिणं ध्रुवं धिक्करिष्यन्ति रथ्यासु सुरपां ब्राह्मणं यथा अहो दुःखमहो कृच्छं यत्र वाच क्षमे तव दुःखमेवं विधं प्राप्तं पुरा कृतमिवाशुभं चिरं खलु मया पापे त्वं पापेनाभिरक्षिता अज्ञानादुपसम्पन्ना रुज्जुरुद्बन्धिनी यथा रममाणस्त्वया सार्धं मृत्युं त्वां नाभिलक्ष्यति बालो रहसि हस्तेन कृष्णसर्पमिव स्पृशं मया ह्यपीतृकः पुत्रः समहात्मा रुदात्मना तं तु मां जीवलोकोऽयं नूनमाक्रोष्टुमर्हति बालिशो बत कामात्मा राजा दशरथो भृशम् श्रीकृते यः प्रियं पुत्रं वनं प्रस्तापयिष्यति व्रतैश्च ब्रह्मचर्यैश्च गुरुभिश्चोपकर्षितः भोगकाले महात्कृच्छ्रं पुनरेव प्रपत्स्यते नालं द्वितीयं वचनं पुत्रो मां प्रतिभासितुं सवनं प्रव्रजेत्युक्तो बाढमित्येव वक्ष्यति यदि मे राघवः कुर्याद्वनं गच्छेति भासितः प्रतिकूलं प्रियं मे स्यान्नातो वत्सः करिष्यति शुद्धभावो हि भावं मे न तु ज्ञास्यति राघवे हि वनं प्राप्ते सर्वलोकस्य धिकृतं मृत्युरक्षमणीयं वां नयिष्यति यमक्षयं मृते मयि गते रामे वनं मनुजपुङ्गवे इष्टे मम जने शेषे किं पापं प्रतिपत्स्यसे कौसल्या मां च रामं च पुत्रौ च यदि हास्यति दुःखान्यसहति देवी मामेवानुमरिष्यति कौसल्यां च सुमित्रां च मां च पुत्रैस्त्रिभिः सह पक्षिप्य नरके सा त्वं कैकेयी सुखिता भव मया रामेण च त्यक्तं शाश्वतं सत्कृतं गुणैः इक्ष्वाकुकुलमोक्षभ्यं आकुलं पालयिष्यसि
प्रियं चेद्भरतस्यैतद्रामप्रव्राजनं भवेत् मास्मा मे भरतः कार्षीत् प्रेताकृत्यं गतायुषः हन्ता नार्ये ममामित्रे सकामा भव कैकेयी मृते मयि गते रामे वनं पुरुषपुङ्गवे सेदानीं विधवा राज्यं सपुत्राकारयिष्यसि त्वं राजा पुत्री वादेनान्यवसो मम वैश्वनि अकीर्तिश्चातुला लोके ध्रुवः परिभवश्च मे सर्वभूतेषु भावघ्ना यथा पापकृतास्तदा कथं रथैर्विभुर्यात्वा गजाश्चैवश्च मुहुर्मुहुः पद्भ्यां रामो महारण्ये वत्सो मे विचरिष्यति यस्यात्वाहारसमये सूदाः कुण्डलधारिणः अहं पूर्वाः पचन्ति स्म प्रशस्तं पानभोजनं सकथं नु कषायानि तिक्तानि कुटुकानि च भक्षयन् वन्यमाहारं सुतो मे वर्तयिष्यति महार्हावस्त्रसंवीतो भूत्वा चिरसुघोषितः काषाया परिधानस्तु कथं भूमौ निवस्यति कस्यैतद्दारुणं वाक्यम् एवं विधमचिन्तयम् रामस्यारण्यगमनं भरतस्याभिषेचनं धिगस्तो योषितो नामा शटाः स्वार्थपराः सदा न ब्रवीमि श्रियः सर्वा भरतस्यैव मातरम् अनर्थभावेऽर्थपरे नृशंसे ममानुतापाय निविष्टभावे किमप्रियं पश्यसि मन्निमित्तं हितानुकारिण्यथवापि रामे परित्यजेयुः पितरो हि पुत्रान् भार्याः पतिंश्चापि कृतानुरागाः कृत्स्नं हि सर्वं कुपितं जगत् स्यात् दृष्ट्वैव रामं व्यसने निमग्नम् अहं पुनर्देवकुमाररूपम् अलङ्कृतं तं सुतमाज्रवन्तं नन्दामि पश्यन्नपि दर्शनेन भवामि दृष्ट्वैव पुनर्युवेव विनापि सूर्येण भवेत् प्रवृत्तिर्वर्षात् वज्रधरेण वापि रामं तु गच्छन्तमितः समीक्ष्या जीवेन्न कश्चित् विदितेन स मे विनाशकामा महिता ममित्रान् मा वासयं मृत्युमिवात्मनस्त्वां चिरं बताङ्केन धृतासि सर्पी महाविषातेन हतोऽस्मि मोहात् मया च रामेण च लक्ष्मणेन प्रशास्तु हीनो भरतस्त्वया सह पुरं च राष्ट्रं च निहत्य बान्धवान् ममाहितानां च भवाभिहर्षिणी नृशंसवृत्ते व्यसनप्रहारिणी प्रसह्यवाक्यं यदिहाद्य भाषसे न नामते केन मुखात् पतन्त्यथो विशीर्यमाणः दशना सहस्रधा न किञ्चिदाहाहितमं प्रियं वचो न वेत्ति रामः परुषाणि भासितुं कथं नु रामे ह्यभिरामवादिनी ब्रवीषि दोषान् गुणनित्यसम्मते प्रताम्य वा प्रज्वल वा प्रणश्य वा सहस्रशो वा स्फुटिका महीं वज्रा न ते करिष्यामि वचः सुदारुणं ममाहितं केकय राजपांसनि क्षुरोपमां नित्यमसः प्रियं वदां प्रदुष्टभावां सकुलोपघातिनीं न जीवितुं त्वां विषहे मनोरमां दिधक्षमाणां हृदयं सबन्धनं न जीवितं मेस्ति कुतः पुनः सुखं विनात्मतेजेनात्मवतः कुतो रतिः ममाहितं देवि न कर्तुमर्हसि स्पृशामि पादावपि ते प्रसीद मे स भूमिपालो विलपन्ननाथवत् श्रिया गृहीतो हृदयेति मात्रया पपात देव्याश्चरणो प्रसारिताम्बुभावो संस्पृश्य यथातुरस्तथ स भूमिपालो विलपन्नाथवत् श्रिया गृहीतो हृदयेति मात्रया पपात देव्याश्चरणो प्रसारिताम्बुभावो संस्पृश्य यथातुरस्तथ तत्सदिति श्रीमद्रामायणे वाल्मीकये आदिकाव्ये चतुर्विंशतिसहस्रिकां संहितायाम् अयोध्याकाण्डे कैकेयी निवर्तनप्रयासो नाम 12 सर्गः।